इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्रमोदी अद्य सायंकाले नवदिल्ल्याः करियप्पा पथसञ्चलनक्षेत्रे वार्षिक राष्ट्रिय कैडेट कोर इत्यस्य युवसभां सम्बोधयिष्यति। प्रधानमन्त्री नरेन्द्रमोदी अद्य राजस्थानस्य भीलवाड़ा जनपदं गत्वा लोकदेवस्य भगवतः देवनारायणस्य जयन्त्याः अवसरे एकं कार्यक्रमं सम्बोधयिष्यति। केन्द्रीय गृहमन्त्री अमितशाहः उत्तर कर्णाटके राष्ट्रिय विज्ञान विश्वविद्यालयस्य आधारशिलां संस्थापयिष्यति। अपि च ओडिशायाः राउरकेलास्थिते बिरसा मुण्डा क्रीडांगणे विश्व चषक हॉकी क्रीडायां भारत दक्षिणयोः संघर्षः अद्य संध्यायां 7 वादने भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी अद्य सायंकाले नवदिल्ल्याः करियप्पा पथसञ्चलनक्षेत्रे वार्षिक राष्ट्रिय कैडेट कोर इत्यस्य युवसभां सम्बोधयिष्यति। अस्मिन् वर्षे राष्ट्रिय कैडेट कोर स्वकीयं 75वां स्थापनावर्षम् आचरति। आयोजनेऽस्मिन् राष्ट्रिय कैडेट कोर इत्यस्य 75 सफलवर्षाणाम् उपलक्ष्ये प्रधानमन्त्री विशेष डे कवर इति 75 रूप्यकाणां विशिष्ट स्मारक मुद्रायाः विमोचनं करिष्यति। प्रधानमन्त्री नरेन्द्रमोदी अद्य राजस्थानस्य भीलवाड़ा जनपदं गत्वा लोकदेवस्य भगवतः देवनारायणस्य जयन्त्याः अवसरे एकं कार्यक्रमं सम्बोधयिष्यति। कार्यक्रमोऽयं भगवतः देवनारायणस्य जन्मस्थले मालासेरी डोंगरी इति ग्रामे आयोजयिष्यति। श्रीदेवनारायणः भगवतः विष्णोः अवतारः अपि मन्यते। केन्द्रीय गृहमन्त्री अमितशाहः उत्तर कर्णाटके राष्ट्रिय विज्ञान विश्वविद्यालयस्य अद्य आधारशिलां संस्थापयिष्यति। केन्द्रीय सूचना प्रसारण मन्त्री अनुराग ठाकुरः उक्तवान् यत् भारतं संघाई सहयोग संघटना SCO इति चलचित्रोत्सवम् एतदर्थम् आयोजयति येन SCO इति क्षेत्रे चलचित्रनिर्माणस्य विविधाः प्रविधयः चलचित्राणां विविधता च प्रदर्शिताः भवेयुः। अमुना प्रोक्तं यत् चलचित्रसहभागिता कार्यक्रमाणाम् आदानप्रदानं युवा चलचित्रनिर्मातृणां प्रोत्साहनञ्च समेत्य अस्य अद्भुतक्षेत्रस्य विविधसंस्कृतीनां मध्ये विनिमयसेतुरचनार्थम् अपि अस्य उत्सवस्य आयोजनं विधीयते। एकस्य प्रश्नस्य उत्तरे श्रीठाकुरः उक्तवान् यत् बॉयकाट इति विरोधाभियानं वातावरणं प्रदूषयति। चलचित्रादीनां निरीक्षणाय निरीक्षणसंघः प्रवर्तते यो हि स्वकार्यं नितरां सम्यक्तया निभालयन्नस्ति। G20 स्टार्टअप 20 एंगेजमेंट ग्रुप इत्याख्यस्य सहभागिता समूहस्य प्रारम्भिकम् उपवेशनम् अद्य हैदराबादे भविष्यति। अस्मिन् उपवेशने G20 देशानां प्रतिनिधयः पर्यवेक्षकदेशानां विशेषरूपेण आमन्त्रिताः सदस्याः बहुपक्षीय संघटनानां प्रतिनिधयश्च उपस्थास्यन्ति। एतान् अतिरिच्य भारतीय स्टार्टअप इत्यस्य परितन्त्रमपि समावेक्ष्यति। द्विदिवसव्यापि उपवेशने आगामिवर्षाणाम् अवसरे G20 देशानाम् उद्यमशीलता विषये नवाचार प्राथमिकतासु नीतिगत संस्तुतिषु च चर्चाः भविष्यन्ति इति आशास्यते। उपवेशने स्टार्टअप उपक्रमं सहायितुं नवोद्योगिभ्यः औद्योगिकेभ्यः निवेशकेभ्यः नवाचाराभिकरणेभ्यः प्रमुख पारिस्थितिक पक्षेभ्यश्च विविध विषयेभ्यः वैश्विक विमर्श सर्जनस्य आशा वर्तते। अस्मिन् वर्षे गुरुग्रामे जनवरी 3 निर्धारित शिखरोपवेशनस्य आयोजनात् पूर्व देशस्य विभिन्न भागेषु त्रीणि आयोजनानि विधास्यन्ते। 30वां राष्ट्रिय बाल विज्ञान कांग्रेस कार्यक्रम ह्यः गुजरातस्य अहमदाबादे आरब्ध। गुजरातस्य विज्ञान प्रौद्योगिकी विभागस्य सचिव विजय नाहेरा सम्मेलनस्यास्य उद्घाटनम् अकरोत्। अन्ते क्रीडावार्तायां। ओडिशायाम् आयोज्यमाने FIH हॉकी विश्वचषके अद्य भारत दक्षिण अफ्रीका देशयोर्मध्ये राउरकेलायाः बिरसा मुण्डा क्रीडांगणे प्रतिस्पर्धा भविष्यति इति वार्ताः।